श्लोक 1 धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकः पाण्डवाश्चैव किमकर्वथा संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा Welcome to Suntron Entertainment Guaranteed. आचार्यमुपसंगम्य राजावचनमब्रवीत् पश्वेतां पाण्डुपुत्राण आचार्यमहतीं च मुं व्यूढाधिपतिपुत्रेण तव शिष्येण धीमता अत्र शूरमहेश्वास लीलार्जुना समायुधि विराटश्च पदश्च महारथः कृष्णकेतुचेकितानः काशीराजश्च वीर्यवान् कुरुजित्कुन्तिभोजश्च शैवच्छनरपुङ्गवः युधामन्यश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायक मम सैन्यस्य संज्ञातं तान् भ्रमीमि ते भवान् भीष्मश्च कर्णश्च प्रपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितम्